वेदः सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रम् पवित्रम् सत्यो जातम् प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनादिभवे भवश्रवान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतरमणाय नमो मनुर्मनाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये अशुभतये नमो नमः नमः सर्वमानाय व्यातिनीनां पतये नमो नमः कटुवाय शङ्गिने नमो निषङ्गिरेतस्कराणां पतये नमो नमो वञ्जते परिवञ्जते ॐ अस्य श्रीरुद्रास्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्ठस्कन्दः सङ्घर्षमूर्ति स्वरूपो यो सावादित्य परमपुरुषस्य सो रुद्रो देवता राजस्य प्रसवस्य विजस्य कृतस्य सुमस्य देवेभ्यो वाचमुद्यासकं सुसौखेन्याः मनुष्येभ्यस्तमा देव अवन्तु शोभायै पितरो नुमदन्तु स्वाहा सर्वेषां शिवप्रसादसिद्धिरस्तु. Shraddha Seva Trust is celebrating Mahashivratri Mahotsavam. Today is the special day because of Shanivaram and Pradosham, Shani Pradosham. We are starting the Rudrabhishekam, Rudrarchana, Shiva Puja with this Shani Pradosha, and tomorrow also will be doing Rudra Homam, Rudrabhishekam, etc. So, on behalf of all the devotees of this area, Jacksonville area, we are praying for every one of you. If possible, please come and join with us. Please support the temple. Thank you.